तथा समक्षं दहता मनोभवं पिनाकिना भग्नमनोरथा सती निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता तथेति पर्वतस्य अपत्यं स्त्री पार्वती तथा तेन प्रकारेण अक्ष्णोः समीपे समक्षं पुरतः अव्ययं विभक्ति समीप समृद्धि इत्यादिना अव्ययी भावः मनोभवं मन्मथं दहता भस्मीकुर्वता पिनाकिना ईश्वरेण भग्नः खण्डितः मनोरथः अभिलाषः यस्यास्सा तथोक्ता सती हृदयेन मनसा रूपं सौन्दर्यं निनिन्द धिङ्मे रूपं यत् हरमनोहरणाय नालमिति गर्हितवतीत्यर्थः युक्तं चैतदित्याह तथा हि चारुता सौन्दर्यं प्रियेषु पतिषु विषये सौभाग्यं प्रियवाल्लभ्यं फलं यस्यास्सा तथोक्ता सौन्दर्यस्य तदेव फलं यत् भर्तृसौभाग्यं लभ्यते नो चेत् विफलं तदिति भावः अस्मिन् सर्गे वंशस्थं वृत्तं जतौ तु वंशस्थमुदीरितं जरौ इति लक्षणात् इयेष सा कर्तुमवन्ध्यरूपताम् समाधिमास्थाय तपोभिरात्मनः अवाप्यते वा कथमन्यथा द्वयम् तथाविधम् प्रेम पतिश्च तादृशः इयेषेति सा पार्वती समाधिम् एकाग्रताम् आस्थाय अवलम्ब्य तपोभिः वक्ष्यमाणनियमैः करणभूतैः आत्मनः स्वस्य अवन्ध्यरूपताम् सफलसौन्दर्यम् कर्तुम् इयेष इच्छति स्म तपसा शिवम् वशीकर्तुम् उद्युक्ता इत्यर्थः अन्यथा ततः अन्यप्रकारेण कथं वा तद्द्वयम् अवाप्यते किं तद्द्वयम् तथाभूता विधा प्रकारः यस्य तत्तथाविधम् प्रेम स्नेहः येन अर्धाङ्गहरा हरस्य भवेदिति भावः तादृशः पतिश्च यः मृत्युञ्जयः इति भावः द्वयमेव खलु स्त्रीणाम् अपेक्षितम् यत् भर्तृवाल्लभ्यम् जीवत् भर्तृकत्वञ्चेति तच्च तपश्चर्यैकसाध्यमिति निश्चिकाय इत्यर्थः अत्र मनुः यद्दुष्करम् यद्दुरापम् यद्दुर्गम् यच्च दुस्तरम् तत्सर्वम् तपसा प्राप्यम् तपो हि दुरतिक्रमम् इति निशम्य चैनाम् तपसे कृतोद्यमाम् सुताम् गिरीश प्रतिसक्तमानसाम् उवाच मेना परिरभ्य वक्षसा निवारयन्ती महतो मुनिव्रतात् निशम्येति मेना मेनका च गिरीशप्रतिसक्तमानसाम् हरासक्तचित्ताम् तपसे तपश्चरणाय कृतोद्यमाम् कृतोद्योगाम्
सुताम निशम्य श्रुत्वा एनाम पार्वतीम वक्षसा परिरभ्य आलिंग्य महतः मुनिव्रता तपसः निवारयन्ति उवाच। मुनिव्रतादित्यत्र यद्यपि मुनिव्रतस्य मेनकायाः अनीप्सितत्वात् वारणार्थानाम् ईप्सितः इति नापादानत्वं तथापि कृतोद्यमाम् इति मानसप्रवेशोक्तत्वात् ध्रुवमपाये अपादानम् इति अपादानत्वमेव स्यात्। यथाह भाष्यकारः यच्च मिथ्या संप्राप्य निवर्तते तच्च ध्रुवम् अपाये अपादानमिति प्रसिद्धम् इति। मनीषिताः सन्ति गृहेषु देवताः तपः क्व वत्से क्व च तावकं वपुः पदं सहेत भ्रमरस्य पेलवम् शिरीषपुष्पं न पुनः पतत्रिणः। मनीषिता इति हे वत्से मनस ईशिताः इष्टाः मनीषिताः शकन्ध्वादित्वात् साधुः देवताः शच्यादयः गृहेषु सन्ति त्वं ताः आराधयेति शेषः। तपः क्व तवेदं तावकं युष्मदस्मदोः अन्यतरस्यां खञ्चा इत्यण्प्रत्ययः तवकममकावेकवचने इति तवकादेशः। वपुश्च क्व तथा हि पेलवं मृदुलं शिरीषपुष्पं भ्रमरस्य भृङ्गस्य पदं पदस्थितिं सहेत। पतत्रिणः पुनः पक्षिणस्तु पदं न सहेत। अतिसौकुमार्यात् दिव्योपभोगभोग्यं ते वपुः न दारुणतपःक्षमम् इत्यर्थः। अत्र दृष्टान्तालङ्कारः। इति ध्रुवेच्छामनुषा सती सुताम् शशाकमेना न नियन्तुमुद्यमात् क ईप्सितार्थस्थिरनिश्चयम् मनः पयश्च निम्नाभिमुखम् प्रतीपयेत्। इति एवम् अनुशासती उपदिशन्ती मेना ध्रुवेच्छाम् स्थिरव्यवसायाम् सुताम् पार्वतीम् उद्यमात् उद्योगात् तपोलक्षणात् नियन्तुम् निवारयितुम् न शशाक समर्था नाभूत्। तथा हि ईप्सितार्थे इष्टार्थे स्थिरनिश्चयम् मनः निम्नाभिमुखम् पयश्च कः प्रतीपयेत् प्रतिकूलयेत् प्रतिनिवर्तयेदित्यर्थः। निम्नप्रवणम् पय इव इष्टार्थाभिनिविष्टम् मनः दुर्वारमिति भावः। अत्र दीपकानुप्राणितः अर्थान्तरन्यासालङ्कारः। कदाचिदासन्न सखी मुखेन सा मनोरथज्ञम् पितरम् मनस्विनी अयाचतारण्यनिवासमात्मनः फलोदयान्ताय तपः समाधये। कदाचिदिति अथ कदाचित् मनस्विनी स्थिरचित्ता सा पार्वती मनोरथज्ञम् अभिलाषाभिज्ञम् पितरम् हिमवन्तम् आसन्नसखी आप्तसखी सैव मुखम् उपायः मुखम् निःसरणे वक्त्रे प्रारम्भोपाययोरपि इति विश्वः। तेन फलोदयः फलोत्पत्तिः अन्तः अवधिः यस्य तस्मै तपःसमाधये तपोनियमार्थम् आत्मनः स्वस्य अरण्यनिवासम् वनवासम् अयाचत। दुह्याच् इत्यादिना
द्विकर्णकत्वम् अथानुरूपाभिनिवेशतोषिणा कृताभ्यनुज्ञा गुरुणा गरीयसा प्रजासु पश्चात् प्रथितं तदाख्यया जगाम गौरी शिखरं शिखंडिमत् अथेति अथ गौरी अनुरूपेण योग्येन अभिनिवेशेन आग्रहेण तुष्यतीति तथोक्तेन गरीयसा पूज्यतमेन गुरुणा पित्रा कृताभ्यनुज्ञा तपःकुर्विति कृतानुमतिस्सति पश्चात् तपस्सिद्ध्युत्तरकालं प्रजासु जनेषु तदाख्यया तस्याः गौर्याः संज्ञया प्रथितं गौरीशिखरमिति प्रसिद्धमित्यर्थः शिखण्डिमत् न तु हिंस्रप्राणिप्रचुरमिति भावः शिखरं शृङ्गं जगाम ययौ विमुच्य साहारमहार्यनिश्चया विलोलयष्टि प्रविलुप्तचन्दनम् बबन्ध बालारुण बभ्रुवल्कलम् पयोधरोत्सेध विशीर्ण संहति विमुच्येति अहार्यनिश्चया अनिवार्यनिश्चया सा गौरी विलोलाभिः चलाभिः यष्टिभिः प्रतिसरैः प्रविलुप्तं प्रमुष्टं चन्दनं तनान्तरगतं येन तं तथोक्तं हारं मुक्तावलीं विमुच्य विहाय बालारुणबभ्रु बालार्कपिङ्गलं पयोधरयोः स्तनयोः उत्सेधेन उच्छ्रायेण विशीर्णा विघटिता संहतिः अवयवसंश्लेषः यस्य तत्तथोक्तं वल्कलं कण्ठलम्बि स्तनोत्तरीयभूतं बबन्ध धारयामास इत्यर्थः यथा प्रसिद्धैर्मधुरं शिरोरुहैः जटाभिरप्येवमभूत्तदाननम् न षट्पदश्रेणिभिरेव पङ्कजम् सशैवलासङ्गमपि प्रकाशते यथेति तस्याः देव्याः आननम् तदाननम् प्रसिद्धैः भूषितैः प्रसिद्धौ ख्यातभूषितौ इत्यमरः रोहन्तीति रुहाः इगुपधज्ञाप्रीकिरः कः इति कप्रत्ययः शिरसि रुहाः तैः शिरोरुहैः मूर्धजैः यथा मधुरम् प्रियम् अभूत् स्वादुप्रियौ तु मधुरौ इत्यमरः जटाभिः अपि एवम् मधुरम् अभूत् तथा हि पङ्कजम् पद्मम् षट्पदश्रेणिभिः भ्रमरपङ्क्तिभिरेव न किन्तु सहसैवलासङ्गेन सशैवलासङ्गमपि तेन सहेति तुल्ययोगे इति बहुव्रीहिः प्रकाशते शैवलेनापि शोभत एव इत्यर्थः प्रतिक्षणम् सा कृतरोमविक्रिया व्रताय मौञ्जीम् त्रिगुणाम् बभारयाम् अकारि तत्पूर्वनिबद्धया तया सरागमस्यारसना गुणास्पदम् प्रतीति सा देवी प्रतिक्षणम् क्षणे क्षणे कृतरोमविक्रियाम् पारुष्यात् कृतरोमाञ्चाम् त्रिगुणाम् त्रिरावृत्ताम् याम् मौञ्जीम् मुञ्जमयीम् मेखलाम् व्रताय तपसे बभार तदेव पूर्वम् प्रथमम् यस्य तत्पूर्वम् यथा तथा
निबद्धया तया मौंज्या अस्याह देव्याह रसनागुणस्य आस्पदं स्थानं जघनं सहरागेण सरागं सलोहितं अकारि कृतं सौकुमार्यातिशयादिति भावः विसृष्टरागादधरान्निवर्तितः स्तनांगरागारुणिताच्च कंदुकात् कुशांकुरादान परीक्षताङ्गुलिः कृतोक्षसूत्र प्रणयीतयाकरः विसृष्टेति तया देव्या विसृष्टरागात् त्यक्तलाक्षारस रंजनात् अधरात् अधरोष्ठात् निवर्तितः निसृष्टरागात् इति पाठे नितरां त्यक्तलाक्षारागात् रागत्यागेन निष्प्रयोजनत्वादिति भावः तथा स्तनांगरागेण अरुणितात् अरुणीकृतात् पतनसमये तस्य स्तनयोः उपरोधादिति भावः कन्दुकाच्च निवर्तितः कुशांकुराणाम् आदानेन लवनेन परीक्षताः वर्णिताः अङ्गुलयः यस्य सः तथोक्तः करः पाणिः अक्षसूत्रप्रणयी अक्षमालासहचरः कृतः महार्हशय्या परिवर्तनच्युतैः स्वकेशपुष्पैरपि यास्मदूयते अशेतसा बाहुलतोपधायिनी निषेदुषी स्थंडिल एव केवले महार्हेति महान अर्हो मूल्यं यस्यास्सा महार्हा श्रेष्ठा या शय्या तस्यां परिवर्तनेन लुंठनेन च्युतैः भ्रष्टैः स्वकेशपुष्पैरपि या देवी दूयते स्म क्लिश्यते स्म पुष्पाधिकसौकुमार्यादिति भावः सा देवी बाहुलताम् उपधत्ते उपधानीकरोतीति बाहुलतोपधायिनी सती केवले संस्तरणरहिते स्थंडिले भूमौ एव अशेत शयितवती तथा निषेदुषी उपविष्टा च क्वसुश्च इति क्वसुः उगितश्च इति ङीप् भूमावेव शयनादिव्यवहारः न जातु उपरीत्यर्थः पुनर्ग्रहीतुम् नियमस्थया तया द्वयेपि निक्षेप इवार्पितं द्वयम् लतासु तन्वीषु विलासचेष्टितं विलोलदृष्टं हरिणाङ्गनासु च पुनरिति नियमस्थया व्रतस्थया तया देव्या द्वयेपि द्वयं पुनर्ग्रहीतुं पुनरानेतुं निक्षेपः अर्पितमिव निक्षेपत्वेन अर्पितं किमु क्वचित् द्वयीषु इति प्रामादिकः पाठः कुत्र द्वये किन्द्वयम् अर्पितम् इत्याह तन्वीषु लतासु विलास एव चेष्टितं विलासचेष्टितं हरिणाङ्गनासु विलोलदृष्टं चञ्चलावलोकितं च व्रतस्थायां तस्यां तयोः अदर्शनात् लतादिषु दर्शनाच्च अर्पितमिवेत्युत्प्रेक्षा न तु वस्तुतः अर्पणमस्तीति भावः अतन्द्रिता सा स्वयमेव वृक्षकान् घटस्तनप्रश्रवणैर्व्यवर्धयत् गुहोऽपि येषाम् प्रथमाप्तजन्मनाम् न पुत्र
अत्र वात्सल्यमपाकरिष्यति। अतन्द्रितेति सा देवी स्वयमेव अतन्द्रिता असंजाततन्द्रा सती तारकादित्वात् इतच् प्रत्ययः वृक्षकान् स्वल्पवृक्षान् अल्पे इति अल्पार्थे कप्रत्ययः घटावेव स्तनौ तयोः प्रस्रवणैः प्रसृतपयोभिः व्यवर्धयत् गुहः कुमारः अपि प्रथमाप्तजन्मनाम् प्रथमलब्धजन्मनाम् अग्रजातानाम् इत्यर्थः येषाम् वृक्षकाणाम् सम्बन्धि पुत्रवात्सल्यम् सुतप्रेम नापाकरिष्यति। उत्तरत्र कुमारोदयेऽपि न तेषु पुत्रवात्सल्यम् निवर्तिष्यत इत्यर्थः। अरण्यबीजाञ्जलिदानलालिताः तथा च तस्याम् हरिणा विशश्वसुः यथा तदीयैर्नयनैः कुतूहलात् पुरः सखीनाम् अमिमीतलोचने। अरण्येति अरण्यबीजानाम् नीवारादीनाम् अञ्जलयः तेषाम् दानेन लालिताः हरिणाश्च तस्याम् देव्याम् तथा विशश्वसुः विश्रम्भम् जग्मुः समौ विश्रम्भविश्वासौ इत्यमरः। यथा कुतूहलात् औत्सुक्यात् तदीयैः हरिणसम्बन्धिभिः नयनैः नेत्रैः करणैः स्वकीये लोचने सखीनाम् पुरः पुरतः अनेन तेषाम् सम्बन्धसहत्वम् उक्तम्। अमिमीत अक्षिपरिमाणतारतम्यज्ञानाय मानम् चकारेत्यर्थः। केचित्तु सा पार्वती तदीयैः नेत्रैः कुतूहलात् पुरः अग्रे वर्तमानानाम् सखीनाम् लोचने अमिमीत व्रतस्थत्वात् आत्मन इत्याहुः। माङ् माने इत्यस्माद् धातोः लङ् इयमेव खलु विश्वासस्य पराकाष्ठा यदक्षिपीडनेऽपि न क्षुभ्यन्तीति भावः। कृताभिषेकाम् हुतजातवेदसम् त्वगुत्तरासङ्गवतीम् अधीतिनीम् दिदृक्षवस्ताम् ऋषयोऽभ्युपागमन् न धर्मवृद्धेषु वयः समीक्ष्यते। कृतेति कृताभिषेकाम् कृतस्नानाम् हुतजातवेदसम् हुताग्निकाम् कृतहोमामित्यर्थः। त्वचा वल्कलेन उत्तरासङ्गवतीम् उत्तरीयवतीम् त्वगुत्तरासङ्गवतीम् अधीतमस्याः अस्तीति अधीतिनीम् स्तुतिपाठादिकुर्वतीम् इष्टादिभ्यश्च इति इनिप्रत्ययः। ताम् देवीम् दिदृक्षवः द्रष्टुमिच्छवः ऋषयः मुनयः अभ्युपागमन् समुपागताः न चात्र कनिष्ठसेवादोष इत्याह। धर्मवृद्धेषु वयः न समीक्ष्यते न प्रमाणीक्रियते। सति धर्मज्येष्ठे वयोज्येष्ठ्यम् न प्रयोजकमित्यर्थः। तथा च मनुः न तेन वृद्धो भवति येनास्य पलितम् शिरः यो वा युवाप्यधीयानः तम् देवाः स्थविरम् विदुः इति। विरोधिसत्त्वोज्झितपूर्वमत्सरम् द्रुमैरभीष्टप्रसवार्चितातिथि नवोटजाभ्यन्तरसम्भृतानलम् तपोवनम् तच्च बभूव पावनम्। विरोधीति
विरोधिभिः सत्वैः गोव्याघ्रादिभिः उज्झितपूर्वमत्सरम् त्यक्तपूर्ववैरम् हिंसारहितमित्यर्थः। द्रुमैः अभीष्टप्रसवेन इष्टफलेन अर्चिताः पूजिताः अतिथयः यस्मिंस्तत्तथोक्तम्। नवानाम् उटजानाम् पर्णशालानाम् अभ्यन्तरेषु संभृताः सञ्चिताः अनलाः अग्नयः यस्मिंस्तत्तथोक्तम्। तच्च तपोवनम् पावयतीति पावनम् बभूव। अहिंसातिथिसत्काराग्निपरिचर्याभिः जगत्पावनम् बभूवेत्यर्थः। यदा फलम् पूर्वतपःसमाधिना न तावता लभ्यममंस्तकाङ्क्षितम् तदानपेक्ष्य स्वशरीरमार्दवम् तपो महत्साचरितुम् प्रचक्रमे। यदेति सा देवी यदा यस्मिन् काले तावता तावत्प्रमाणेन पूर्वतपःसमाधिना पूर्वेण अनुष्ठीयमानप्रकारेण तपोनियमेन काङ्क्षितम् फलम् लभ्यम् लब्धुम् शक्यम् नामंस्त। अशक्यम् अमंस्तेत्यर्थः। तदा तत्काले अविलम्बेनेत्यर्थः। स्वशरीरस्य मार्दवम् मृदुत्वम् सौकुमार्यम् अनपेक्ष्य अविगणय्य महद्दुश्चरम् तपश्चरितुम् साधयितुम् प्रचक्रमे उपचक्रमे। क्लमम् ययौ कन्दुकलीलया पिया तया मुनीनाम् चरितम् व्यगाह्यत। ध्रुवम् वपुः काञ्चन पद्मनिर्मितम् मृदु प्रकृत्या च ससारमेव च। क्लममिति या देवी कन्दुकलीलया कन्दुकक्रीडयापि क्लमम् ययौ ग्लानिम् प्राप तया देव्या मुनीनाम् चरितम् तीव्रम् तपः व्यगाह्यत प्रविष्टम्। अत्र उत्प्रेक्षते ध्रुवम् अस्याः वपुः काञ्चनपद्मेन सुवर्णकमलेन निर्मितम् घटितम्। अत एव प्रकृत्या पद्मस्वभावेन मृदु च सुकुमारमपि काञ्चनस्वभावेन ससारम् च कठिनमेव। तथा च तदुपादानकत्वात् देव्याः वपुषः सुकुमारस्यापि तीव्रतपः क्षमत्वम् इत्युत्प्रेक्षार्थः। शुचौ चतुर्णाम् ज्वलताम् हविर्भुजाम् शुचिस्मिता मध्यगता सुमध्यमा विजित्य नेत्र प्रतिघातिनीम् प्रभाम् अनन्यदृष्टिः सवितारमैक्षत। शुचाविति शुचौ ग्रीष्मे शुचिस्मिता विशदमन्दहासा सुमध्यमा पार्वती ज्वलताम् दीप्तिमताम् चतुर्णाम् हविर्भुजाम् अग्नीनाम् मध्यगता सती नेत्रे प्रतिहन्तीति ताम् नेत्रप्रतिघातिनीम् प्रभाम् सावित्रम् तेजः विजित्य न विद्यते अन्यत्र दृष्टिः यस्याः सा अनन्यदृष्टिः सती सवितारम् सूर्यम् ऐक्षत ददर्श। ग्रीष्मे पञ्चाग्निमध्यस्थो वर्षासु स्थण्डिलेशयः इति स्मरणात् पञ्चाग्निमध्ये तपश्चचारेत्यर्थः। तत्र सवितैव पञ्चमोऽग्निः अग्निः सविता सवितैवाग्निः इति श्रौतलिङ्गात्। तथातितप्तम् सवितुर्गभस्तिभिः मुखम् तदीयम् कमलश्रियम् दधौ अपाङ्गयोः
केवलमस्य दीर्घयोः शनै शनै श्यामिकया कृतं पदम्। तथेति सवितुः सूर्यस्य गभस्तिभिः किरणैः तथा पूर्वोक्तप्रकारेण अतितप्तं संतप्तं तस्याः इदं तदीयं मुखं कमलश्रियं कमलस्य शोभां दधौ प्राप। यथा रवितापात् कमलं नम्लायति प्रत्युत विकसति तथा तदीयं मुखं आसीदिति भावः। किन्तु अस्य मुखस्य दीर्घयोः अपाङ्गयोः केवलं नेत्रान्तरयोरेव शनैः शनैः मन्दं मन्दं श्यामिकया कालिम्ना पदं स्थानं कृतं। तयोः सौकुमार्यादित्यर्थः। अयाचितोपस्थितमम्बुकेवलम् रसात्मकस्योडुपतेश्च रश्मयः बभूव तस्याः किल पारणाविधिः न वृक्षवृत्तिव्यतिरिक्तसाधनः। अयाचितेति अयाचितोपस्थितम् अप्रार्थितोपनतम् केवलम् अम्बु उदकम् रसात्मकस्य अमृतमयस्य उडूनां नक्षत्राणां पतिः चन्द्रः तस्य रश्मयश्च तस्याः पार्वत्याः पारणाविधिः अभ्यवहारकर्म बभूव। तावन्मात्रसाधनकः अभूदित्यर्थः। साध्यसाधनयोः अभेदेन व्यपदेशः साधनान्तरव्यावृत्त्यर्थः। किलेति प्रसिद्धौ वृक्षाणां या वृत्तिः जीवनोपायः तद्व्यतिरिक्तं साधनम् उपायः यस्य सः तथोक्तः पारणाविधिः न बभूव। वृक्षोऽपि अयाचितोपस्थितेन मेघोदकेन इन्दुकिरणैश्च जीवतीति प्रसिद्धम्। अम्बिकापि तावन्मात्रम् अवालम्बते इत्यर्थः। निकामतप्ता विविधेन वह्निना नभश्चरेणेन्धनसम्भृतेन सा तपात्यये वारिभिरुक्षितानवैः भुवा सहोष्माणममुञ्च दूर्ध्वगम्। निकामेति विविधेन पञ्चविधेनेत्यर्थः। नभश्चरेण खेचरेण आदित्यरूपेणेत्यर्थः। इन्धनसंभृतेन काष्ठसमिद्धेन वह्निना निकामम् अत्यन्तं तप्ता सा अम्बिका तपात्यये ग्रीष्मान्ते प्रावृषीत्यर्थः। नवैः वारिभिः ऊक्षिता सिक्ता सती भुवा पञ्चाग्नितप्तया सह ऊर्ध्वगम् ऊर्ध्वप्रसृतम् ऊष्माणम् बाष्पम् अमुञ्चत्। ग्रीष्मोष्मबाष्पमूष्माणम् इति यादवः। स्थिताः क्षणम् पक्ष्मसु ताडिताधराः पयोधरोत्सेधनिपातचूर्णिताः वलीषु तस्यास्खलिताः प्रपेदिरे चिरेण नाभिम् प्रथमोदबिन्दवः। स्थिता इति उदकस्य बिन्दवः उदबिन्दवः। मन्थौदन इत्यादिना उदकशब्दस्य उदादेशः। प्रथम उदबिन्दवः प्रथमविशेषणात् बिन्दूनां विरलत्वं बहुवचनात् नातिविरलत्वञ्च गम्यते। तथा च चिरत्वनाभ्यन्तरगमनयोः निर्वाहः। तस्याः पार्वत्याः पक्ष्मसु नेत्रलोमसु क्षणं स्थिताः
स्थितिं गताः स्थिताः इत्यनेन पक्ष्मणां सान्द्रत्वं क्षणमिति स्नैघ्यं च गम्यते अनन्तरं ताडितः व्यथितः अधरः ओष्ठः यैस्ते तथोक्ताः एतेन अधरस्य मार्दवं गम्यते ततः पयोधरयोः स्तनयोः उत्सेधे उपरिभागे निपातेन पतनेन चूर्णिताः जर्जरिताः कुचकाठिन्यादिति भावः तदनु वलीषु उदररेखासु स्खलिताः निम्नोन्नतत्वादिति भावः इत्थं चिरेण न तु शीघ्रं प्रतिबन्धबाहुल्यादिति भावः नाभिं प्रपेदिरे प्रविष्टाः न तु निर्जगुमुः एतेन नाभेः गाम्भीर्यं गम्यते अत्र प्रतिपदं अर्थवत्वात् परिकरालङ्कारः शिलाशयां ताम् अनिकेतवासिनीं निरन्तरासु अन्तरवातवृष्टिषु व्यलोकयन् उन्मिषितैस्तडिन्मयैः महातपःसाक्ष्य इव स्थिताः क्षपाः शिलाशयाम् इति निरन्तरासु नीरन्ध्रासु अन्तरे मध्ये वातो यासाम् तादृश्यः याः वृष्टयः तासु अन्तरवातवृष्टिषु न निकेते गृहे वसतीति अनिकेतवासिनीम् अनावृतदेशवासिनीम् इत्यर्थः शिलायाम् शेते इति शिलाशयाम् शिलातलशायिनीम् अधिकरणे शेतेः इत्यच्प्रत्ययः ताम् पार्वतीम् साक्षाद्द्रष्टा साक्षी साक्षाद्द्रष्टरिसंज्ञायाम् इति इनिप्रत्ययः तस्य कर्म साक्ष्यम् महातपसः साक्ष्ये स्थिताः क्षपाः तडिन्मयैः विद्युद्रूपैः उन्मिषितैः अवलोकनैः व्यलोकयन्निव इवेति चक्षुषा विलोकनमेव उत्प्रेक्ष्यते साक्ष्यं तु आदित्यचन्द्रावनिलोनलश्च द्यौर्भूमिरापो हृदयं यमश्च अहश्च रात्रिश्च उभे च सन्ध्ये धर्मश्च जानाति नरस्य वृत्तम् इति प्रमाणसिद्धत्वात् नोत्प्रेक्षम् इति अनुसन्धेयम्